वायव्यं चण्डिका पातु, उत्तरे चण्डिका भवतु, वैशानं चण्डिका पातु, मृधादश्चण्डिका ददा चण्डिका रक्षते कन्नं सुतं श्रीचण्डिकावतु, भ्रातरं भगिनीं सर्वं चण्डिका रक्षते सदा, बन्धुवर्गकुटुम्बानि दासिदासं ततः रक्षते चण्डिका देवी मातृभावन महेश्वरी, गजवाजिगवं सर्वं जन्तूनां सर्वपरपशु रक्षते चण्डिका देवी शिवभावेन शाम्भवी, वास्तुवृक्षादिकं सर्वं चण्डिका रक्षते सदा, शैन शशैन वर्गाणं चण्डिका परिरक्षतु, श्मशाने प्रान्तरे हरण्ये चण्डिका पातु सर्वदा, राजद्वारे रणे घोरे पर्वते वारणे स्थले अग्निवज्रादिदुर्जगविवादि शत्रुसङ्कट चण्डिका पातु सर्वत्र यथाधेनुसुतं प्रति। इति देवऋदङ्गस्ते त्रैलोक्यं मङ्गलाभिधं त्रैलोक्यं मङ्गलङ्नामो कवचं परिकर्तते। इदं कवचमज्ञात्वा रुद्रचण्डीं परित्यजति सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। इदं कवचमज्ञात्वा।